सत्पक्षप्रसरश्चतां परिमलप्रोद्बोधबद्धोत्सवो विम्लानो न विमर्दने मृतरसः प्रत्यन्दनाद्वीकभूः ईशस्येष निवेशितः पदयुगे भृङ्गायमानं चेतो मे रमयत्वविघ्नमनघो न्यायप्रसूनाञ्जलिः इत्येतन् मङ्गलाचरणेन उदयनाचार्यैः कुसुमाञ्जलिग्रन्थः आरब्धः। मध्ये बहवः ईश्वरं कथं के पक्षिणः कया कया रीत्या ईश्वरम् अङ्गीकुर्वन्ति इत्यपि प्रतिपादिताः। यथोपपत्तिकः नैयायिकैरपि अङ्गीक्रियते इति प्रतिज्ञातञ्च। किमर्थमयं ग्रन्थस्य आरम्भणीयः इत्युक्तौ मननव्यपदेशभाक् इत्यनेन श्रुतस्य अर्थस्य युक्तिभिः निश्चयः करणीयः इति अयमेव मननपदवाच्यः। एतदर्थमयं ग्रन्थः आरभ्यते इति प्रतिज्ञातञ्च। तदर्थं तत्र पञ्चतयी विप्रतिपत्तिः इति ईश्वरविषये पञ्चविप्रतिपत्तयः प्रदर्शिताः। प्रथमा विप्रतिपत्तिः एवं प्रदर्शितः अलौकिकस्य परलोकसाधनस्य अभावादिति। किमर्थम् एवं विप्रतिपत्तिः कृता इति चेत् तत्र बहुभिः प्रकारैः ईश्वरः साधयिष्यते। तत्र जीवनिष्ठं यददृष्टं तदधिष्ठातृतया तन्निमित्तकारणत्वेन च ईश्वरः साधयितुं प्रवृत्तः उदयनाचार्यैः। तदर्थं यदि अलौकिकं परलोकसाधनमेव यदि नास्ति तर्हि जीवसमवेत अधिष्ठातृतया ईश्वरः न साधयितुं शक्यते। तदर्थम् ईश्वरः नास्ति इति एतद् वक्तुं प्रथमा विप्रतिपत्तिः। तर्हि अलौकिकं परलोकसाधनम् अर्थात् अदृष्टे पर्यवसन्नम् अदृष्टादिकम् अङ्गीकर्तव्यं तदधिष्ठातृतया च ईश्वरः सिद्ध्यति इति। तर्हि अलौकिकं परलोकसाधनं कुतः अङ्गीकर्तव्यम्? अधिष्ठातृत्वं नाम अधिष्ठातृत्वं च तत्र यथा मुक्तावल्याम् आत्मेन्द्रियाधिष्ठाता इत्यस्य परम्परया चैतन्यसम्पादकः इति व्याख्यातं। तद्वत् प्रकृतेऽपि यथा जीवे अदृष्टं भवेत् तथा अयं नियमयति, नाम निमित्तकारणं भवति इत्येकं। द्वितीयं च कर्मकारयति। अधिष्ठातृत्वं नाम तत् साक्षात् तत् साक्षात्कर्तृत्वस्य तदनुगुणप्रवर्तकत्वम् एवं नाम अतीन्द्रियं गुरुत्वादिवत् अतीन्द्रियम् अदृष्टम् ईश्वरेणैव प्रत्यक्षीकर्तुं शक्यते इति विवक्षया तदधिष्ठातृत्वम् इति तत्र साक्षात्कृत्य प्रवर्तकत्वम् उभयमपि अदृष्टं सिद्ध्यति। तत्र श्लोके अस्ति साक्षात्कारिणि नित्ये परस्थितौ इति कुसुमाञ्जलौ साक्षात्कर्तृत्वम् उक्तमस्ति। विना तत् साक्षात्कारे उपदेशः अपि कर्तव्यः। विना साक्षात्कारं प्रवर्तकत्वं न सम्भवति। अत एव प्रवर्तकत्वेनैव आदौ किं साक्षात्कारेण प्रवर्तकत्वं जीवस्य न भवति। अदृष्टप्रवर्तकत्वं स्वादृष्टप्रवर्तकत्वं सम्यक् प्रवर्तकत्वं जीवस्य वर्तते। आचार्यरीत्या यागस्यापि प्रवर्तकत्वम् अस्ति। यागोऽपि अदृष्टं जनयन् प्रवर्तयति, परम्परया प्रवर्तयति। साक्षात् कर्तृत्वस्य प्रवर्तकत्वम् तथा अग्रे गत्वा यागस्वरूपमेव कारणं भवति इति शङ्कापि सङ्गच्छते तस्मिन्। योगिनां साक्षात्कर्तृत्वम् अस्ति, स्वादृष्टसाक्षात्कर्तृत्वम् अस्ति, प्रवर्तकत्वम् अस्ति इति। यः योगी यागं करोति सः प्रवर्तकः इति आचार्योक्तरीत्या यदा भवति तत्र साक्षात्कर्तृत्वमप्यायाति इति ईश्वरे अस्ति, तत् योगिन्यप्यस्ति इति तत्सर्वं द्वितीयस्तबके योगिनः प्रवर्तकाः भवन्तु इति प्रश्नः तत्र क्रियते एव। प्रथमतः अधिष्ठातृत्वं साक्षात्कर्तृत्वे सति प्रवर्तकत्वे वचितमस्ति। तदनन्तरं
किं भवति परलोकस्य अलौकिकस्य परलोकसाधनस्य सिद्धिः सत्त्वे प्रवर्तकत्वमेव किञ्चित् विशिष्य यदि योगिव्यावृत्तये परिष्क्रियते तर्हि तदा साक्षात्कारः यः विवेशितः तस्य परित्यागः करणीयो भवति इति तस्मात् तदर्थम् अलौकिकं परलौकसाधनं साधयितुं तैः उपक्रमः कृतः। सापेक्षत्वात् अनादित्वात् वैचित्र्यात् विश्ववृत्तितः प्रत्यात्मनियमात् भुक्तेः अस्ति हेतुरलौकिकः इति तैः उपक्रमः कृतः। नाम एकैकहेतौ व्यभिचारः तर्कः इत्यादि परम्परया सर्वेपि हेतवः उपस्थाप्यन्ते। तत्र सापेक्षत्वा इति प्रथमतः उक्तम्। नाम यद्यत् घटपटादिकं कार्यं दृश्यते तत् सर्वमपि सापेक्षमस्ति। नाम किमपि कारणं तस्य अवश्यम् अपेक्षते इति साध्यते, हेतुमत्वं तत्र साध्यं। तत्र हेतुः अस्ति सापेक्षत्वमिति। तर्हि विवादपदं यद् घटपटादिकं तत्सर्वं हेतुमत् नाम कारणसहितं सापेक्षत्वात् इति अनुमानं प्रथमम् उक्तं। तत्र सापेक्षत्वं कुतः इति सापेक्षत्वसाधनार्थं कादाचित्कत्वहेतुः उपस्थापितः। सापेक्षत्वं नाम एवम् उक्तं सावधिकत्वं नाम यस्य अपेक्षा वर्तते, घटपटादीनां कपालाद्यपेक्षा इत्यादि कारणापेक्षा वर्तते, कालापेक्षा देशस्य अपेक्षा नाम कालः देशः एवं सामग्री एतत् सर्वं यदा एकत्री भवति तदा घटपटादीनाम् उत्पत्तिर्भवति इति कृत्वा सापेक्षत्वम् एवं एतद् विवक्षया उक्तम्। हेतुमत्वं कारणत्वं साध्यते, कारणवत्वं साध्यते। नाम कारणवत् किञ्चित् कारणम् अवश्यम् अपेक्षते, यतोहि सापेक्षत्वा इति नाम एवं विवक्षितं। यदा कदाचित् एवमेव घटापटादीनाम् उत्पत्तिर्न भवति, किन्तु तेषां किमपि एतत् काले एव उत्पत्तिः इति नियमः यः सः अत्र सापेक्षपदेन नियमसहितत्वम् इति वक्तुं शक्यते। नाम यस्मात् एतानि कारणानि भवन्ति तदा एव अयम् उत्पत्तिः इति नियमः। तस्मात् न तथा अस्ति एवं वक्तव्यं नाम तत्र विवादपदं सहेतुकं हेतुमत् सापेक्षत्वा इति तत्र अनुमानप्रयोगः कृतः। तत्र सापेक्षत्वं गगनादिवत् यस्मात् नित्यं नास्ति अनित्यमस्ति इति कृत्वा सापेक्षत्वं वक्तुं शक्यते। अवधिमत्वा इति तर्हि ईश्वर इदानीं न सिद्धः किल। अनन्तरं तु आचार्याणां प्रश्नः भवति प्रथमतः अयं क्रमः किल, प्रथमतः अनिष्टं साधयति, अनन्तरं द्वितीयं किमस्ति अलौकिकस्य परलोकसाधनस्य अभावात् अन्यथापि परलोकसिद्धिः सम्भवात्। तस्मात् सापेक्षत्वं नाम सावधिकत्वं हेतुमत्वं साध्यं सावधिकत्वं परं तत्रैव सापेक्षत्वरूपहेतुः कदाचित्कत्वहेतुना सिद्ध्यति इत्यपि उक्तं। परन्तु तैः उच्यते नाम अवधिमत्वञ्च तदेव इतादृशघटादिकमस्ति नेतः पूर्वं तस्मात् अवधिमान् घटः तदा च सहेतुकत्वं कादाचित्कत्वं
हा कादाचित् कत्वं हेतु तर्हि सापेक्षत्वेन तर्हि विवादपदं सापेक्षं कादाचित् कत्वा इति अनुमानप्रयोगः सापेक्षत्वं साध्यते सापेक्षत्वेन किमपि न न साध्यते इति मूले मूले एव इदम् अस्ति किल न तु कदाचित् न तु कदाचित् एवं तर्हि स्यादेव स्यादेव न स्यादेव न तु कदाचित् स्यादिति कदाचित् प्रथमस्तबकार्थः एतत् कारिकया सङ्गृहीतः तस्मात् तर्हि सापेक्षत्वं कादाचित्कत्वेन सिद्धम् एवञ्च सापेक्षत्वात् अनादित्वात् इति किमर्थम् उक्तम् इत्युक्तौ यस्मात् एतत् प्रवाहः अस्ति सृष्टिप्रलयादौ प्रत्येकं पुनः घटोत्पत्तिः नाशः घटान्तरोत्पत्तिः इत्येवम् अनित्यपदार्थानां सर्वेषाम् उत्पत्तिः नाशः इति यः दृष्टः सः अनादिरस्ति इति कृत्वा अनादित्वं तद्गतम् अनेन पदेन उक्तम् एवं सापेक्षत्वात् अनादित्वात् वैचित्र्यात् इत्युक्तम् तदेव एतत् सबकार्थः अनेन सङ्गृहीतः एकैक हेतौ सङ्गतिः एवमेव क्रमेण हेतुनिरूपणमत्र वक्ष्यते तर्हि वैचित्र्यादित्युक्तौ विजातीयं कार्यं कार्यवैजात्यात् कारणवैजात्यमपि विजातीयं कार्यम् उत्पद्यते इति दृश्यते यत् तदनुरोधेन कारणमपि वैजात्यं कल्पनीयम् इति विजातीयकारणैः विजातीयं कार्यम् उत्पद्यते एवं विश्ववृत्तितः इत्युक्तौ प्रेक्षावत् प्रवर्तितः इति अर्थवर्णनं कृतं प्रेक्षावतां यागादौ प्रवृत्तिर्दृष्टा इति कृत्वा अदृष्टम् अलौकिकं फलम् अङ्गीकर्तव्यमिति एवं वैचित्र्यात् विश्ववृत्तितः प्रत्यात्मनियमात् भुक्तेः नाम भोगः सुखदुःखान्यत्र साक्षात्कारः प्रत्यात्मनियतः केषाञ्चित् सुखं केषाञ्चित् दुःखम् इति प्रत्यात्मनि एकदा एकस्यैव आत्मनि इत्यपि नियमः अस्ति इति कृत्वा प्रत्यात्मनियमात् भुक्तेः अलौकिकः कश्चन हेतुः अस्ति इति एतत् सबकार्थः अत्र सङ्गृहीतः अत्र प्रथमतः सापेक्षत्वं विवरणार्थं कादाचित्कत्वेन सापेक्षत्वं सिद्ध्यति इति उक्तं तद्विवरणम् अग्रे कर्तुम् आरब्धम् अयं संसारः केवल दुःखमयः इत्यपि नास्ति निष्फलः इत्यपि न वक्तुं शक्यते यदि तथा स्यात् तथा सति अयं संसारः सर्वदैव स्यात् सर्वदा दुःखमयः इति कृत्वा सर्वदैव स्यात् अथवा दुःखमयः इति कृत्वा कदाचिदपि न स्यात् इति तेन कादाचित्कत्वं तस्य नोपपद्येत तस्मात् एवम् अङ्गीकर्तव्यं सुखमिश्रितं सुखमपि अस्ति दुःखमपि अस्ति इति कृत्वा इदं संसारः अङ्गीकर्तव्यः तदर्थम् अस्य कादाचित्कत्वम् उपपद्यते इति नाम कुलावादीनां सर्वेषां सुखमपेक्षते इति कृत्वा घटनिर्माणादिकं कृत्वा विक्रयणादिकं क्रियते तेन धनलाभः सुखं भवति इत्यादिकम् एवमेव अन्येषामपि दुःखं सुखमिति सुखदुःखानुरोधेनैव सर्वोऽपि संसारः प्रवर्तते इति कृत्वा तत्रैव तदा सति कादाचित्कत्वम् उपपद्यते केवलं दुःखमयत्वे कादाचित्कत्वं नोपपद्यते तस्मात् कादाचित्कत्वम् उपपद्यते दुःखमयत्वे कस्यापि पुरुषस्य कुत्रापि प्रवृत्तिरेव न भवति इति कृत्वा किमपि कार्यं न भवति न भवेत् जगति दुःखमयेव संसारः तत्तु सुखार्थं प्रयतते तथैव दुःखमयः इति जानाति चेत् कुतः प्रवर्तते दुःखमयेवेति जानाति परन्तु अग्रे सुखं स्यादिति सुखमेव नास्ति चेत् सुखमिति वस्तु नास्ति चेत् तथा तस्मात् तद् केवलं दुःखमयः इत्येव प्रतिज्ञातं तस्मात् सुखमेव इति सुखं लभ्य परन्तु दुःखाभावार्थं यतते इति तु स्यात् खलु तत् तस्मादेव इति दुःखमयः यदि अनुभवविरोधः वक्तुं शक्यते अभ्युपेत्य कादाचित् समर्थनार्थं किल अयं प्रयत्नः भावार्थं तु प्रयत्नः सम्भवी दुःखमयः एव इति पक्षे तु दुःखभावार्थं प्रयत्नः भवति सुखं तु नास्ति आचार्योक्तः दुःखमयः ग्रन्थे सुखदुःखमयः इत्यत्र प्रयोजनम् उक्तमस्ति वा न प्रयोजनं तर्हि किमर्थं क्लेशः अयं संसारः कादाचित्कः कादाचित्कः अनुभूयते
एवं कदाचित् गत्वात् सहेतुकत्वं अदृष्टं न स्यात् सुखमेव दुःखमेव इति नियमस्य उभयात्मकः संसारः अतः अदृष्टं वाक्यार्थः एवं खलु। तर्हि सापेक्षत्वात् इत्यस्य कादाचित्कत्वे हेतुना साधितः तत्र पुनः तत्र उच्यते कादाचित्कत्वम् एवमपि सम्भवति नाम अकस्मादेव पदार्थाः उत्पन्नाः इत्यपि वक्तुं शक्यते। किमर्थं सापेक्षत्वं भवता उच्यते नाम सावधित्वं नापेक्षते अकस्मादेव पदार्थाः उत्पद्यन्ते इति अकस्मादेव इति पक्षः आरब्धः। तदर्थं तैः कारिका एवमुक्ता किम् अकस्मादेव इत्यपि न हेतुभूतनिषेधो न स्वानुपाख्यविधिर्न च हेतुभूतनिषेधो न स्वानुपाख्यविधिर्न च स्वभाववर्णनानैवम् अवधेर्नियतत्वतः इति कारिका उक्ता। तर्हि तत्र हेतुभूतनिषेधः न अत्र एवं विकल्प हेतुभूतिनिषेधो न नाम हेतुः इत्युक्तौ कारणनिषेधः अपि न किन्तु सत्तानिषेधः अपि न भूतिः इत्युक्तौ सत्ता तद्निषेधः अपि न हेतुभूतिनिषेधो न भूतिः विद्यमानं भवनं विद्यमानत्वम् उत्पत्तिः स्थितिः लयः भवनं नाम उत्पत्तिः नाम तत्र अर्थद्वयविवक्षया अपि व्याख्यातं स्थितिः एवञ्च उत्पत्तिः एतद्वयं तत्रापि विकल्पद्वयं कृत्वा उत्पत्तिः तर्हि हेतुभूतिनिषेधो न हेतुः नाम कारणं कारणनिषेधः न इत्यस्ति तस्य कः अर्थः इति विकल्पः अकस्मात् इत्येन किं विवक्षितम् अकस्मात् इत्यनेन कारणेन विनापि उत्पद्यते इति वा हेतुभूतिनिषेधः हेतुनिषेधः इति अन्वयः क्रियते चेत् कारणेन विना उत्पद्यते इत्यर्थो वा इति एकः विकल्पः लभ्यते। भूतिनिषेधः इत्यनेन एवं कस्मादपि न भवति कारणात् किमपि कारण अपेक्षया विना न भवति इति विवक्षया अकस्मात् भवति इति वा अथवा अकस्मादेव भवति पूर्वं तस्य स्थितिर्न भवति कस्मात् स्थितिः न भवति स्वस्मादेव उत्पद्यते इति अर्थः लभ्यते। स्वानुपाख्यविधिः नाम स्व अनुपाख्यादेव उत्पत्तिः स्व अनुपाख्य स्वस्मात् अनुपाख्यात् इति स्वस्य विधिः अनुपाख्यस्य विधिः इति एवं स्वस्मादेव भवति इति स्वपद स्वस्मादेव भवति इति विधिः एवं अनुपाख्यात् भवति इति विधिः इति एते कल्पः लभ्यन्ते। एतदुत्तरं स्वभाववर्णना इति तत्र गम्यते। तर्हि अत्र इदानीं विना कारणम् उत्पद्यते इति वक्तुं न शक्यते। यदि विना कारणम् उत्पद्यते तर्हि पूर्वमपि कारणं नासीत् इति कृत्वा पूर्वमपि तस्य स्थितिः भवनं प्रसज्यते ततः पूर्वमपि कारणं नास्ति इति कृत्वा तत्रापि भवनं प्रसज्यते एवम् अग्रेपि कारणं नास्ति इति कृत्वा अग्रेपि भवनं प्रसज्यते इति कृत्वा पूर्वं परतः मध्ये च तस्य सत्त्वमेव प्रसक्तम् इति कृत्वा सदाचरत्वमेव स्यात् यदि विना कारणम् उत्पद्यते इति उच्यते तथा सति तस्मात् हेतुनिषेधः कर्तुं न शक्यते अकस्मादित्यनेन एवं भूतिनिषेधः अपि कर्तुं न शक्यते यतोहि अग्रेपि कारणं नास्ति इति अग्रेपि कारणं मास्तु अनादितः इदं वस्तु स्यात् एतावता अनादित्यर्थं पूर्वं विना कारणम् यदि तस्य स्थितिः निश्चीयते तर्हि पूर्वमपि कारणं नासीत् इति कृत्वा पूर्वमपि स्थितिः ततः पूर्वमपि कारणं नासीत् ततः पूर्वमपि अग्रे कारणं नास्ति अनादित्वं भवति नित्यत्वं भवति इत्यस्य आवश्यकता नास्ति इति मन्ये। एवं परम् आपादयितुं तु शक्यते अग्रेपि तस्मात् इति हेतुनिषेधः कर्तुं न शक्यते इत्युक्तम् एवं भूतिनिषेधः अपि कर्तुं न शक्यते किम्
यतोहि उत्पत्तिरेव यदि नास्ति इति तस्य निषेधः क्रियते तर्हि कदाचिदपि उत्पत्तिर्नास्ति चेत् तर्हि तस्य पदार्थस्य कदापि सत्त्वं न स्यात् इति कृत्वा भूतिनिषेधः अपि कर्तुं न शक्यते। एवं स्वस्मादेव उत्पत्तिः इत्यपि वक्तुं न शक्यते। स्वं प्रति स्वस्य कारणत्वे आत्माश्रयः एव तद्विवक्षेव तत्र स्वस्मात् स्वस्य उत्पत्तिरपि न भवितुमर्हति। यतोहि कारणत्वमिति पौर्वापर्यरूपं भवति, पौर्वापर्यञ्च भेदनिष्ठं। स्वं स्वस्य पूर्वं भवितुं न भेदनिष्ठं नाम भिन्नयोरेव पूर्वापरिभावः भवति। हा भेदाधिष्ठान उत्पत्तिरेव न भवति चेत् तर्हि तस्य कदापि सत्त्वं न स्यात् इति। नाम पूर्वपक्षे सदाचरत्वापादितम्, अस्मिन् पक्षे स्थितिरेव न स्यात्, तस्य पदार्थस्य असत्त्वम् आपादितम् इति भवननिषेधः इति भावः। उत्पत्तिः एव नास्ति यदि तर्हि पूर्वमपि नोत्पद्यते कदापि नोत्पद्यते चेत् पदार्थः एव नास्ति। वाक्यं किमस्ति भवनप्रतिषेधे प्रागिव पश्चादपि अभवनम् अविशेषादित्यस्ति। अभिप्रायः प्राग् अभवनं कुतः इत्युक्तौ उत्पत्तिः नास्ति इति कृत्वा पश्चादपि अभवनं किम् अविशेषात् वक्तुं शक्यते, इदानीमपि न स्यात्। अनुपत्तिः का इति चेत् कादाचित्कत्व व्याघातः एवं पदार्थास्तु एवं प्रागिव पश्चादपि न भवन्ति। एवं कादाचित्कत्वमपि तैः उक्तं। कादाचित् पूर्वम् असत्त्वे सति इदानीं सत्त्वमपि अपेक्षते। प्राग् असत्त्वम् एवञ्च इदानीं सत्त्वम्, इदं कादाचित्कत्वं भवति। प्रकृतिः इदानीम् अविशेषात् इति परतः अपि अभवनं यदि आपद्यते तर्हि कादाचित्कत्वं व्याघातः इति कादाचित्कत्वस्वरूपं निर्वचनं कृत्वा स्वरूपनिर्वचनं कृत्वा तस्य व्याघातः उक्तः। एवं कादाचित्कत्वं न स्यात् यदि भवननिषेधः क्रियते चेत्। एवं हेतुभूतिनिषेधो न स्वस्मात् स्वस्य उत्पत्तिरित्यपि न वक्तुं शक्यते। कारणत्वम् अव्यवहितपूर्ववर्तित्वं तच्च भेदे एव सम्भवति, स्वस्य स्वावयवितपूर्ववर्तित्वं न भवति इति कृत्वा कार्यकारणभावः भेदाधिष्ठानः इति कृत्वा तदपि वक्तुं न शक्यते। एवञ्च अनुपाख्यविधिः इत्यपि वक्तुं न शक्यते। कार्यकारणभावः पदार्थमध्ये समर्थनीयः इति प्रवृत्तिः। यदि कार्यकारणभाव एव इदानीम् एतावत्पर्यन्तं कुत्रापि न सिद्धः तर्हि कार्यकारणयोः हेतुसापेक्षत्वम् इति अयं विषयः कथम्? अयं विकल्पः द्वितीयविप्रतिपत्तेः विषयः भवति। नाम कार्यकारणभावे एव न सिद्धः इति साङ्ख्यमतखण्डप्रस्तावे बौद्धमतप्रस्तावे च उपपादयिष्यते। इदानीं सहेतुकत्वं समर्थः, इदानीं कार्यकारणभावः समर्थनार्थं प्रवृत्तिरस्ति। इदानीम् अयं घटः सापेक्षः कदाचित् एवं रीत्या सहेतुकत्वसमर्थनम् आरब्धम्। अनन्तरम् अन्ततो गत्वा अदृष्टपर्यन्तं सहेतुकत्वम् अदृष्टरूपहेतुपर्यन्तं गमनं कर्तव्यम् इति विचारः वर्तते। यदि कुत्रापि कार्यकारणभाव एव न सिद्धः तर्हि कथम् अस्य अनुमानस्य प्रवृत्तिः? पौर्वापर्यविचारस्य वा? कार्यकारणभावः न सिद्धश्चेत् पौर्वापर्यम् इति तु अङ्गीकर्तव्यमेव सर्वैरपि दार्शनिकैः। तद्विना तु उत्पत्तिः न वक्तुं शक्यते। पूर्वं सामग्री अस्ति इति कृत्वा अग्रे उत्पत्तिः न किमपि कार्यकारणभावः इति शब्दं त्यक्त्वा अन्यविधः किञ्चित् पदार्थः तेन अङ्गीकर्तव्यमेव अवश्यम्, अन्यथा तस्य प्रक्रिया एव नोपपादितुं शक्यते इति। तद्बुद्धो निधाय पौर्वापर्यञ्च भेदाधिष्ठानमिति कृत्वा तद्विना न भवति इति स्वस्मात् स्वस्य भवनमिति वक्तुं न शक्यते इति आपादनं सर्वम्। तस्मात् भवननिषेधोऽपि न अनुपाख्यत्वे पक्षेपि सदातनत्वापत्तिः इति अस्त्येव। तस्मात् यस्य उपाख्यं नाम शब्दात् निर्देशः कर्तुं न शक्यते इति तद् अनुपाख्यं भवति। तादृश अनुपाख्यविधिः इत्यपि वक्तुं न शक्यते। तस्य अनुपाख्यस्य पूर्वमपि सत्त्वात् अग्रेपि सत्त्वात् सर्वदा एव तस्य स्थितिः स्यात् इति कृत्वा सदातनत्वमेव अस्मिन् पक्षेपि आपादितम्। अनुपाख्यात् उत्पत्तिः इति अनुपाख्यस्य सत्त्वमिति न अनुपाख्यस्य नाम अनुपाख्यस्य सम्बन्धः इति अनुपाख्यस्य सम्बन्धः इति किम्? अनुपाख्यस्य सम्बन्धः एव नास्ति। अनुपाख्यात् उत्पत्तिर्नास्ति। अनुपाख्यस्य हेतुत्वे सदातनत्वापत्तेः इति दोषः दत्तः। कथं सदातनत्वम्? तस्मात् मया तथा प्रतिपादितम्। अनुपाख्यस्य हेतुत्वे अनुपाख्यं पूर्वमेव अतः एवम् आपादनीयम्। अनुपाख्यं पूर्वमेव घटम् उत्पादयति इति नियमः
नास्ति एव पर्यवस्यते तदा कार्यं तदेव स्यात् तदेव अनुपाख्यस्य हेतुत्वे सदात्मत्वापातः नित्यत्वापातः अनुपाख्यस्य हेतुत्वाभावात् पूर्वमेव इदानीमपि नास्ति इदानीमपि हेतुर्नास्ति तर्हि इति कृत्वा सदातनत्वम् अनुपाख्य हेतुकत्वम् अप्रसिद्धम् अनुपाख्य अप्रसिद्धम् अनुपाख्य हेतुकत्वम् अप्रसिद्धं चेत् अप्रसिद्धम् अनुपाख्य हेतुकत्वम् यदि स्वीक्रियते तर्हि पूर्वं कुतः नास्ति पूर्वमपि अनुपाख्य हेतुकत्वम् अप्रसिद्धमेव अनुपाख्येपि किञ्चित् पारिभाषिकं हेतुत्वं यदि उच्यते तदापि तत् वस्तुनः कादाचित्त्वे नोपयोगी भवति सर्वम् अप्रसिद्धम् तस्मात् नित्यत्वं स्यात् अनुपाख्य हेतुकत्वम् अनुपाख्य हेतुकत्वं पूर्वं तु इदानीम् अप्रसिद्धम् पूर्वमपि अप्रसिद्धम् इति कृत्वा सदातनत्वम् अप्रसिद्धो सत्यामपि यदि पदार्थः उच्यते तर्हि पूर्वमपि स्यादित्यः एवम् अप्रसिद्धौ सत्यामपि पदार्थः स्वीक्रियन्ते तर्हि पूर्वमपि स्युः अग्रेपि भवेयुः इति कृत्वा सदातनत्वापत्तिः तस्मात् अनुपाख्यविधिः अपि वक्तुं न शक्यते एवं स्वभाववर्णनैवम् इति इत्र तस्य एवम् अर्थवर्णनं कृतं नाम न अस्माभिः हेतुनिषेधो वा भूतिनिषेधो वा अथवा अनुपाख्यविधिर्वा स्वस्मात् वा उत्पत्तिः न उच्यते किन्तु स्वभावः इत्येव उच्यते किं स्वभावः इत्यनेन विवक्षितम् इत्युक्तौ अनपेक्षैव किञ्चित् नियतदेशवत् नियतकालवत् कालवत्वमेव अत्र स्वभावपदेन विवक्षितं तत् स्वभावः इत्यनेन इदमेव विवक्षितमिति तथास्ति पृच्छते एवं गगनत्वस्य तथा इति तर्हि गगनत्वदृष्टान्तः कस्मिन् विषये यथा नियतदेशवत् नियतकाल सम्बन्धः तस्य अस्ति तद्वत् अस्यापि स्वभावः इत्यस्य विवक्षापि अनित्यानामपि नियतदेशवत् नियतकालवत् सम्बन्धः भवति यथा वा घटे नास्ति तर्हि नियतदेशे इत्यनेन तद् विवक्षणीयं यथा आकाशत्वं घटे नास्ति किन्तु गगने एव तद्वत् घटत्वादिकोऽपि अन्यत्र नास्ति किन्तु घटे घटादिष्वेव एवं च तस्मिन्नेव काले च सम्बन्धः इति इति समवायिकरणं तर्हि समवायेन कपाले एव भवति इति तद्देशे विद्युत् स्वभावनियमो किल सा पङ्क्तिः किल एवं इति अयमेव स्वभावपदेन विवक्षितः इति तथास्ति उच्यते यदि अपेक्षा अनपेक्षैव नियतदेशवत् नियतकालसम्बन्धः इति भवता उक्तम् तथा नोक्तं तत्र आरण्यसन्तान दृष्टान्तः तत्र अन्तः वर्तन्ते सुसन्तानशून्यैः समवायैः आरब्धः इत्यस्य मया गृहीतः तत्र तु अयं सन्तानः नास्ति वह्निसन्तानः नास्ति परमाणु सा भवितरी प्रलये तु परमाणु सा भवितरी इत्युक्तं दृष्टान्ते वह्निसन्तानः तत्र किं वैजात्यम् उक्तं तत्र उद्भूतरूप अनाश्रयाः भुञ्जीकृतं कथा नास्ति वह्निः आरणेयवह्निः आरणिस्थवह्निना जायते सः वह्निः अप्रत्यक्षः भवति तावानेव तावानेव विशेषः यत्र बीजं कपालम् अन्यत् घटः अन्यत् कपालत्वं घटे अस्ति इति वर्णितं
अतः कपाले अस्ति इति वर्णितः कपाले एव अस्ति तत्र वारणेयवर्णिरपि अन्यस्मिन् अस्ति इति उक्तं अस्मिन् स्तवकेपि तद्विषये दृष्टान्तः सम्प्राणशून्यैः समवादिभिः भवद्भिः जायते न तथा तु न अत्रैव तद्विषये नाम व्यक्त्यपेक्ष एव कार्यकारणं पश्यन्तु तत्रापि व्यवस्था भवति किल यस्मात् कस्माचित् भवति यस्मात् कस्माचित् भवति इति तथैव अत्रापि उच्यते अजातीयेव कार्यन्तु अस्तु तदेव भवदुक्तमेव स्वीक्रियताम् तथापि व्यवस्था अस्ति किल यस्मात् कस्माचित् जायते उत्पादितुं किमपि व्यवस्था तु अस्ति तदेव अत्रापि इतरत्रापि तस्य व्यभिचारः नोच्यते इदानीं वेत्रबीजादि कदलीकाण्ड उत्पत्तिनियमेपि वेत्रबीजमेव न कदलीकाण्डम् उत्पादयति दुष्टवेत्रबीजम् उत्पादयति दोषः अग्निसंयोगादिरूपः तेन च तत्र वेत्रबीजत्वं नश्यते कदलीबीजत्वं सम्पत्स्यते ततः परमेव कदलीकाण्डः तेन उत्पद्यते तत्र अस्य व्यभिचारः कुत्रापि नास्ति अर्जनं तत्र दोषः सः विषय अनन्तरं तस्य अयं कार्यकारणभावः अपि अत्र उच्यते एतत् सदृशः एव व्यक्त्यपेक्षया बौद्धमतखण्डनावसरे तदेवमेव बौद्धमतखण्डनावसरे जात्यपेक्षया कार्यकारणभावः न किन्तु व्यक्त्यपेक्षया कार्यकारणभावः एव वक्तव्यः अत एव फूत्कारेण तृणादिषु एव वह्निरुत्पद्यते एवं अरणिनिर्मन्थनेन अर्णावेव वह्निरुत्पद्यते एवं मणौ प्रकाशः तरणिकिरणवशात् उत्पद्यते इति दृष्टान्तं प्रदर्श्य जात्यपेक्षया न कार्यकारणभावः किन्तु व्यक्त्यपेक्षया एव कार्यकारणभावः स्वभाववर्णनापि वक्तुं न शक्यते यतोहि अवधेर्नियतत्वतः इति नाम देशकालमादाय भवता प्रतिपादितम् अनपेक्षैव देशकालसम्बन्धः नियतदेशकालसम्बन्धः इति उक्तं तथापि तत्र इतर अनपेक्षेण यदि देशकालसम्बन्धः उच्यते तर्हि एतत् काले एव तस्य उत्पत्तिः इति नियमः कर्तुं न शक्यते अवधिः न भवति इति कृत्वा पुनः सदातनत्वं स्थिरमेव भवति तत्र इदानीं स्वभावः इति पूर्वपक्षी आरब्धः तदर्थं प्रागभावः एव अवधिर्भवतु इति समाधानम् आरब्धं तेन तथा सः अन्यः अवधिः यदि आवश्यकः तर्हि प्रागभावो वा भावो वा इति अन्यः इदानीं तत्र स्वभावः अस्य पदार्थस्य एतद्देशे एतत् काले स्वभावः इति निर्णेतुं न शक्यते तस्य यतोहि यदि अपेक्षा इति भवता अनपेक्षैव देशकालसम्बन्धः इत्युक्तं यस्मात् यदि अपेक्षा नास्ति तर्हि अस्मिन् काले एतत् कालसम्बन्धः एतद्देशसम्बन्धः नियततया वक्तुं न शक्यते इति कृत्वा यदा पुनः पूर्वमपि उत्पत्तिः आपादितुं शक्यते तद्भवति इति स्वभावः तर्हि तस्मिन्नेव काले उत्पत्तिः इति नियमः वक्तुं न शक्यते नियतदेशकालसम्बन्धः इति यः नियमः सः स्वभावनिर्वचनम् एवं कृतं स्वभावशब्दार्थविकल्पं कृत्वा खण्डनम् एवमेव स्वभावशब्दार्थः एवं तत्र उक्तः अनपेक्षैव कस्य नियतदेशकालसम्बन्धः इति तेन प्रतिपादितं तत्र नियतदेशकालसम्बन्धः इत्यनेन किं विवक्षितम् इति तत्र विकल्पः कृतः अनपेक्षैव इति किल स्वभावः गगनादीनामपि काराचित्कत्वापत्तिः इति स्वभावः तत्रापि अस्ति गगनस्य स्वभावः इति कृत्वा गगनादीनामपि काराचित्कत्वम् इत्यापादयितुं शक्यते इति प्रतिबन्ध्यादि उत्तरं दत्तम् तत्र यदि न तत्र किम् अवयवादीनां सामग्री तत्र उत्पत्तिः तस्य वक्तुं न शक्यते गगनादीनां यतोहि तस्य आद्यक्षणः इत्यादिकं वक्तुं न शक्यते पूर्वकालादिकं तस्य न भवति अस्य इति कृत्वा तत्र उत्पत्तिः आपादयितुं न शक्यते इति गगनस्य यदि वारणं तुल्यं घटपटादीनामपि तथैव वारयितुं शक्यते पूर्वकालसम्बन्धः यदा भवति नाम पूर्वकाले सामग्रीणां सम्बन्धः तस्य कालस्य
यस्मिन् काले समग्रसामग्री भवति तत्क्षणसम्बन्धः यदा भवति तद् अग्रिमक्षणे उत्पत्तिर्भवति इति इदं कार्यकारणभावपरिवसनं स्वीकर्तुं शक्यते चेत् किमर्थं स्वभावः इति वक्तव्यमिति कार्यकारणभावे अनेन परिवसानं कृतं तत्र एवं ततः स्वभाववर्णनयोः इत्यादिकम् उक्त्वा अन्ततो गत्वा तत्र एवं प्रतिपादितं बौद्धमतमपि खण्डयित्वा एकेन सापेक्षत्वात् नियतावधिकत्वम् अस्ति इति कृत्वा स्वभाववर्णना कर्तुं न शक्यते इत्येव तैः उक्तम् नियतावधिकत्वं तदेव नियतावधिकत्वम् इदमेव कारण प्रागभावादिकृतसामग्री यदा सम्पद्यते तदेव तस्य अवधिर्भवति इति कृत्वा नियतावधिकत्वम् अस्त्येव गगनादिवत् गगनादौ कायाचित्कत्ववारणाय यद् उत्तरं दत्तं तत् सावधिकत्वं घटादिनमपि सर्वस्य भवतः स्वभावत्व अनुपपत्तेः एवं विमर्शः सर्वस्य भवतः गगनादीनां सर्वसाधारण्येन भवतः तर्हि स्वभावत्वं तस्य नोपपद्यते इति यदि नित्यस्य अनित्यस्य साधारण्येन नित्यस्वभावदीभवत् कश्चन धर्मविशेषः स्वभावः भवति असाधारणः पदार्थः स्वभावः यथा गगनत्वं गगनस्यैव तथा स्वभावः सर्वेषामस्ति इति देशकालसम्बन्धः एव सर्वदा भवतः कादाचित्कत्वं व्याघात इति तुल्यपरिहारः नाम देशकालसम्बन्धः सर्वसाधारणः एकम् अनेकस्वभावं नाम व्याघातात् देशकालसम्बन्धः यः स्वभावः उक्तः सः सर्वसाधारणः इति कृत्वा गगनादिवत् नित्यत्वम् आपादितं कादचित्कत्व व्याघातस्य भवति इति निगमनसरे अन्ते सापेक्षत्वात् अनादित्वात् वैचित्र्यात् विश्ववृत्तितः इत्यत्र विश्ववृत्तितः इति हेतौ निरूपणं कृत्वा समापयामि तत्र नाम तत्र एकं विषयं वक्तुमिच्छामि नाम दृष्टेनैव कार्यं सम्भवति चेत् अदृष्टपर्यन्तं किमर्थम् अनुधावनं कर्तव्यम् इति शङ्कां कृत्वा तदर्थं अदृष्टमपि स्वीकर्तव्यम् यतोहि एतावत्पर्यन्तं वृद्धानां प्रवृत्तिः यागादौ दृष्टा अस्ति न हि यागेन किमपि दृष्टं फलं भवति इति सर्वैः अनुभूयते तदर्थं तत्र किञ्चित् अदृष्टं फलं स्वीकर्तव्यमेव इति तदा तत्र न तस्य प्रतारणार्थं सः यागादौ प्रवर्तनं कुर्यात् इत्यादिकं सम्भवति जनः दातरि मानयितरि च दातरि मानयितरि च रज्यते प्रख्यातिर्भवति इति कृत्वा दानादिकं करोति राजा इति तत्र आपादितम् इति तेन आपादितं परं तस्य कल्पयितुं शक्यते तदर्थं प्रतायमाने कश्चिदेकः इति उक्तं परं तत्र वृद्धः यदि प्रतारणं करोति बालान् तर्हि वृद्धः स्वयं कथं प्रवर्तेत तत्र इति युक्तिः उक्ता फलायानं न कर्मातिशयं विना इति कारिकया पुस्तकं न उद्घाटयति आवश्यकं चेत् वयं पश्यामः तद् अन्तिमकारिकया तदेव साधितम् इति चेत् तर्हि तुल्यं तत्र यागध्वंसस्यैव अपूर्वं विनैव यागध्वंसस्यैव यागध्वंस व्यापारद्वारा एव यागस्य स्वर्गसाधनत्वमस्तु इति तत्र स्वीक्रियताम् इति चेत् न तत्र तु कथमस्ति यागध्वंसः तु अनन्तः अस्ति अनन्तत्वात् इदानीं फले जातेपि पुनः फलान्तरोत्पत्तिप्रसङ्गः अस्ति इति चेत् इदम् अपूर्वं स्वीक्रियते चेदपि भवन्मते क्लेशः अस्ति इति आपादयति नैयायिकः मीमांसकानाम् उपरि